ओंकार शंभ सर्वेन्द्राय नमः। ओंकारोद्यान गोकिलाय नमः। ओंकार नीलजगराजय नमः। ओंकारारण्यकुञ्जराय नमः। ओं नगराज सुधाजानये नमः। ओं नगराज निजालयाय नमः। ओं नवमानिक्यमालाढ्याय नमः। ओं नवचन्द्रशिखामणये नमः। ओं नन्दिदासेरमौनीन्द्राय नमः। ओं नन्दीशादिमदेशिकाय नमः। ओं मोहानलसुधासाराय नमः। ओं मोहाम्बुजसुधाकराय नमः। ओं मोहान्धकारधरणये नमः। ओं मोहोत्प्रणवोपनये नमः। ओं भक्तज्ञानाब्धिसीतांसवे नमः। ओं भक्ताज्ञानतृणानलाय नमः। ओं भक्ताम्बोधसहस्रांसवे नमः। ओं भक्तये गणागणाय नमः। ओं भक्तये वरागेन्द्रवे नमः। ओं भक्तागोकदिवाकराय नमः। ओं गजाननादिसम्पूज्याय नमः। ओं गिरिधर्मोज्ज्वलाकृतये नमः। ओं गङ्गाधरदिव्यांगाय नमः। ओं गङ्गामङ्गिरसज्जडाय नमः। ओं गणाम्बरसंवेदाय नमः। ओं गणामुक्तमूर्धजाय नमः। ओं वदनाब्जदिजाब्जश्रिये नमः। ओं वदनेन्द्रस्वरद्विजाय नमः। ओं वरदानीकनिपुणाय नमः। ओं वरदीनोज्ज्वलकराय नमः। ओं वनवासस्मृताय नमः। ओं वनविदेकलोलभाय नमः। ओं तेजपुञ्जगणाकाराय नमः। ओं तेजसामविभासकाय नमः। ओं तेजानां तेजप्रदाय नमः। ओं तेजोमयनिजाश्रमाय नमः। ओं दवितानन्दसङ्ग्रामाय नमः। ओं दरहास्थिताङ्गनाय नमः। ओं दयारसुदास्तवे नमः। ओं दरिद्रजनदेवतये नमः। ओं धीरेन्द्रस्फटिकाकाराय नमः। ओं धीरेन्द्रमुकुटोज्ज्वलाय नमः। ओं धीरोपारसिकाय नमः। ओं विष्णुन्द्रव्यप्रदाय नमः। ओं नानाभरणमुद्राङ्गाय नमः। ओं नारीसम्मोहनार्तये नमः। ओं नारब्रह्मरसस्वादिने नमः। ओं नागभूषणप्रभुजाय नमः। ओं त्रिनिधगन्धर्वाय नमः। ओं मूर्धामूर्तजगद्भुजये नमः। ओं मूलाज्ञानतमोपादवे नमः। ओं मूर्तिमत्कल्पपादवाय नमः। ओं करुणानित्यसङ्काराय नमः। ओं तद्रीवादनतत्पराय नमः। ओं तरुमूलैकनिलकाय नमः। ओं दत्तजाम्बूनदप्रभाय नमः। ओं दत्तपुष्परसत्त्वादये नमः। ओं तमनोडुपलोचनाय नमः। ओं यमसन्नतसत्कीर्तये नमः। ओं यमसंयुताय नमः। ओं यतिरुपधराय मौनिने नमः। ओं यतीन्द्रोपासविग्रहाय नमः। ओं मन्दारकाधरविराय नमः। ओं मदनायुधसुन्दराय नमः। ओं मन्दस्करसंसक्राय नमः। ओं मदराधरवल्लभाय नमः। ओं मञ्जीरमञ्जुपादाब्जाय नमः। ओं मणिपट्टोल्लसत्कटये नमः। ओं हस्ताङ्गुलिजन्मुद्राय नमः। ओं हठयोगपरोत्तमाय नमः। ओं हंसजव्याय
विजयाय नमः ओम चक्राजामलजीविताय नमः ओम चंद्रशास्त्रादिगुणाय नमः ओम जलजात्यादिगुणगाय नमः ओम स्वाभाविकफीकात्मने नमः ओम स्वानुभूतिविजये नमः ओम स्वाराज सम्पदध्यक्षाय नमः ओम स्वात्मारामपदामतये नमः ओम हाडावरकायुडाय नमः ओम हासोदस्वाय नमः ओम हालादोज्जलकराय नमः ओम हाग्रग्रन्थिविमोचकाय नमः ओम श्रीमेधारण्यनामूर्ति स्वामिने नमः ओम श्रीमत्परमहंसपरिव्राजकाजात्यभक्ततीर्थानन्द सद्गुरुभ्यो नमः। सर्वभूतदमनाय
विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो यस्तु सदा शिवो। नमो हिरण्यभागवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये वसुपतये नमो नमः। नानाशुद्धपुष्पाणि यथा कालोद्भवानि च भक्त्या दत्तानि पूजार्थं गृहाण परमेश्वर। मन्त्रपुष्पाञ्जलिं समर्पयामि। ॐ जो देवानां प्रथमं पुरस्तात् विश्वादियो रुद्रो महर्षिः हिरण्यगर्भं वत्सजायमानकं स नो देवशुभया स्मृत्या संयुनक्तो यस्मात् परन्नापरमस्ति किञ्चित् तस्मान्नानि योनज्जायते रिक्तयवस्तत्तो विविधिक्षत्रे कस्ते नेहं पूर्णं पुरुषेण सर्वं न कर्मणा न प्रजया धनेन त्यागेनैके प्रदत्तमानस्वं परेण नागोनीरङ्गुगायां विभ्राजते यतयो विशन्ति परिमुच्यन्ति सर्वे नगरं विवाहं परमेषु भूतं यत्पुण्डरीकं विदोगस्तस्मिन् यदन्तस्तुपातिसंयो यो वेदादौ सर्वप्रोक्तो वेदान्ते च प्रविष्टितः तत्र प्रकृतिहीनस्य परमेश्वरः। ॐ हर नमः पार्वतीपतये हर महादेव। देवी सुरेश्वरि भगवति गङ्गे त्रिभुवनतारिणि तरलतरङ्गे कङ्कणमौळि विहारिणि विमले महिमा
तमसोमा सद्गमय तमसोमा ज्योतिर्गमय मृत्योर्मा अमृतर्गमय ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति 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 हरि ओम श्री गुरुभ्यो नमः हरि ओम ॐ तच्छिद्योरावणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजं शन्नो अस्तु द्विपदेः शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः Pranams to all the Swamijis and good evening all the viewers. We are assembled here in the presence of Lord Dakshinamurti and all the Swamijis and you all to offer homage, respects and prayers to Swami Omkaranandji on the occasion of Shodashi Puja of Brahmalini Swami Omkaranandji. Today's program will be a few words about Swamiji, Swami Omkaranandji, published in all the leading papers in India. Secondly, importance of Shodashi Puja. Then chanting of Kathopanishad and Bhagavad Gita 8th chapter and conclude with Shanti Mantra. Then we have Swami Viditatmanji's written message in slideshow. We conclude with Swami Paramarthanji tribute to Swami Omkaranandji. That's audio for 10 minutes. So this is from one of the leading papers. It's called Kanchi Sage. Very authentic paper in India. They write like this about Swami Omkaranandji. Vedic scholar Swami Omkaranandji, bracket 64, the authority on Thirukural and many other Tamil scriptures and founder of Shri Swami Chidbhavananda Ashramam, Thene, Madurai, India. Passed away on Monday, May 10th at a private hospital in Madurai. Swami Omkaranandji has also been Pontiff or Mathadipati of Shri Bhuvaneshwari Avadhuta Vidyapeetham at Pudukkottai in Tamil Nadu. Swamiji's mortal remains were laid to rest in front of his ashram in Thene according to Shastras on Monday night itself on May 10 due to COVID-19 restrictions. According to the ashram sources, Swami Omkarananda, when he was alive, chose the place for his samadhi and gave directions to his disciples on how should be laid to rest.
special pujas and other rituals will be arranged in the coming 10 days from May 10th. This is a little bit background of Swami Omkaranji. Born as Manoharan alias Bhusteshwar Sharma to Vaidyanath Ganapati and Alavelu Ammal near Perur, Coimbatore in 1956. He was attracted to the works of Swami Vivekananda, Bhagavad Gita, Upanishads and other scriptures at a very young age. Born in a family steeped in tradition and culture, he adopted the Vedic lifestyle from an early age. An erudite scholar par excellence, Swamiji was well versed in both the Vedas. His eloquence and mastery, both in Tamil and Sanskritam, have earned accolades and words of praise from learned pundits across the country. In 1979, he left home and remained in meditation for 21 days in a hillock near Karamadai, near Coimbatore. During this period, he took a firm decision to become a monk. Swamiji and Swami Paramarthananda, one of the foremost disciples of Swami Dayananda Saraswati. For over 30 years, he has been spreading the Vedantic teachings in spiritual camps held across the globe. Swamiji has established Vedanta Shastra Prachara Trust, through which he trains his students and devotees on the spiritual ways of life. He expounded the essence of some of the sacred texts in Tamil, such as Thevaram, means a Shaiva narrative of epic and Puranic heroes. Tiruvachakam is a volume of Tamil hymns composed by the 9th century Shaivite Bhakti poet. It contains 51 compositions, etc. Bharatiya song and Tirukkural. Tirukkural is the Tamil Veda and the Divine Book. It emphasizes non-violence and morals as virtues for an individual in particular. So the writer concludes with this message. We will very dearly miss his lecture, his support for Tamil and Sanatana Dharma. Now the little bit information about the Shodashi. Shodashi is based on the Prashna, 6th chapter, Prashna Upanishad, 6th chapter, that describes a person as consisting of 16 kalas. The Upanishad talks of Shodasha Kala Purusha as existing in the body, in the lotus of the heart. A jnani is aware of this Shodasha Kala Purusha, from whom Jagat comes out, in whom it is sustained, and to whom it goes back. To indicate this fact, 16 sadhus are invited on the 16th day of passing away and offered bhiksha with 16 items. It is customary to chant the first 3 chapters of the Kathopanishad, followed by Bhagavad Gita and Shanti Mantra. Let's begin now chanting of Kathopanishads. We begin the chanting with Shanti Mantra. We all chant together. Om Sahana Bhavatu
सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। There are different meters. Some of them are understood. So we stand slowly so that we don't make many mistakes. उषं हवै वाजश्रवसः सर्ववेदसंददौ तस्य नचिकेता नाम पुत्र आस तगंहकुमारगं सन्तं दक्षिणासु नीयमानासु श्रद्धाविवेशसु मन्यत् पीतोदका जग्धतृणाः दुग्धदोहानिरीन्द्रियाः अनन्दानाम ते लोकाः तान् स गच्छति पाददत् स होवाच पितरं तत कस्मै मां दास्यसीति द्वितीयं तृतीयं तगं होवाच मृत्यवे त्वा ददामीति बहूनामेमि प्रथमः बहूनामेमि मध्यमः किं स्विद्मस्य कर्तव्यं यन्मयाद्य करिष्यति अनुपश्यता पूर्वे प्रतिपश्य तथा परे सस्यमिव मत्यः पच्यते सस्यमिवाजायते पुनः वैश्वानरः प्रविशति अतिथिर्ब्राह्मणो गृहान् तस्यैतागं शान्तिं कुर्वन्ति हरवैव स्वतोदकम् आशाप्रतीक्षे सकृतं सुमृतां च इष्टापूर्ते पुत्रपशुभश्च सर्वान् एतद्वृत्ते पुरुषास्यल्पमेधसः यस्यामश्नन् वसति ब्राह्मणो गृहे तिस्रो रात्रिर्यदवात् शीघ्रहे मे अनश्नन् ब्रह्मन् अतिथिर्नमस्यः नमस्तेस्तु ब्रह्मन् स्वस्ति मे अस्तु तस्मात् पतित्रीन् वरान् वृणीष्व शान्तसङ्कल्पः सुमना यथा स्यात् वीतमन्युर्गौतमो माभिमृत्यो तत्प्रतिष्ठं माभिवदेत् प्रतीतः एतत्त्रयाणां प्रथमं वरं वृणे यथा पुरस्ताद् भविता प्रतीतः औद्धालकीरारुणिमप्रसृष्टः सुखभ्रातृश्चैता वीतमन्युः त्वां ददर्शमान् मृत्युमुखात् प्रमुक्तम् स्वर्गे लोके न भयं किञ्चिन्नास्ति न तत्र त्वं न जरया बिभेति उभे ते त्वा अशनाया पिपासे शोकातिको मोदते स्वर्गलोके स्वतन्त्रमग्निं स्वर्गमध्येषि मृत्यो प्रवृत्तं श्रद्दधानाय मह्यं स्वर्गलोकामृतत्वं भजन्ते एतद्वितीयेन वृणे वरेण प्रते ब्रवीमि तदुमे निबोध स्वर्गमग्निं नचिकेतः प्रजानन् अनन्तलोकाप्तिमतो प्रतिष्ठां विद्धि त्वमेतं निहितं गुहायां लोकादिमग्निं तमुवाच तस्मै या इष्टिका यावतीर्वा यथा वा स चापि तथोक्तम् अथास्य मृत्युः पुनरेवाहतुष्टः तमब्रवीत प्रीयमाणो महात्मा वरं तवेह्याद्य ददामि भूयः तवैव नाम्ना भवितायमग्निः सृङ्कां चेमाननेकरूपां गृहाण त्रिनाचिकेतस्त्रिभिरेत्य सन्धिं त्रिकर्मकृत्रतिरमृत्यु ब्रह्मजज्ञं देवमीढ्यं विदित्वा
निचायेमागं शान्तिमत्तन्तमेति त्रिनाचिकेतस्त्रयमेतद्विदित्वा य एवं विद्वांश्चिनुते नाचिकेतं समृत्युपाशान् पुरतः प्रणोद्य शोकातिगो मोदते स्वर्गलोके एष तेऽग्निर्नचिकेतः स्वर्ग्यः यमवृणीता द्वितीयेन वरेण एतमग्निं तवैव प्रवक्षन्ते शनासः तृतीयं वरं नचिकेतो वृणीष्व येयं प्रेते विचिकित्सा मनुष्ये अस्तित्तीके नायमस्तीति चैके एतद्विद्यामनुशिष्टस्त्वयाहं वराणामेष वरस्तृतीयः दैवैरत्रापि विचिकित्सितं पुरा न हि सुविज्ञेयमनुरेष धर्मः अन्यं वरं नचिकेतो वृणीष्व मामोत्परोऽसीरतिमासृजैनं दैवैरत्रापि विचिकित्सितं किल त्वं च मृत्योऽयन्यसुज्ञेयमात्थ वक्ता चास्य त्वाद्रगण्यो न लभ्यः नान्यो वरस्तुल्य एतस्य कश्चित् शतायुषः पुत्रपौत्रान् वृणीष्व बहून् पशून् हस्तिहिरण्यमश्वान् भूमेर्महदायतनं वृणीष्व स्वयं च जीवशरदो यावदिच्छसि एतत्तुल्यं यदि मन्यसे वरं वृणीष्व वित्तं चिरजीविकाञ्च महाभूमौ नचिकेतस्त्वमेधि कामानां त्वामकामभाजं करोमि ये ये कामा दुर्लभा मर्त्यलोके सर्वान् कामान् छन्दतः प्रार्थयस्व इमा रामाः सरथाः सतूर्याः न हीदृशा लम्भनीया मनुष्यैः आभिर्मत्प्रत्ताभिः परिचारयस्व नचिकेतो मरणं मानुप्राक्षीः शोभावामर्त्यस्य यदन्तकैतत् सर्वेन्द्रियाणां जरयन्ति तेजः अपि सर्वं जीवितमल्पमेव तवैव बाहास्तव नृत्यगीते न वित्तेन तर्पणीयो मनुष्यः लप्स्यामहे वित्तमद्राक्ष्म चेत्वा जीविष्यामो यावदीशसि तत्त्वं वरस्तु मे वरणीयः स एव अजीर्यताममृतानामुपेत्य जीर्यन्मर्त्यः क्वदस्तः प्रजानन् अभिद्यायन् वर्णरतिप्रमोदान् अतिदीर्घे जीविते को रमेत यस्मिन्निदं चिकित्सं सन्ति मृत्यो यत्साम्परागे महति ब्रूहिणस्तत् योऽयं वरो गूढमनुप्रविष्टः नान्यं तस्मान्नचिकेता वृणीते अन्यच्छ्रेयोदन्यदुतैव प्रेयः ते उभे नानार्ते पुरुषगंसीनितः तयोः श्रेय आददानस्य साधु भवति हीयतेऽर्थाध्यवुप्रेयो वृणीते श्रेयश्च प्रेयश्च मनुष्यमेतः तौ सम्परीत्य विविनक्ति धीरः श्रेये उधीरोऽभिप्रेयसो वृणीते प्रेयो मन्दो योगक्षेमात् वृणीते सत्वं प्रियान् प्रियरूपागुश्च कामान् अभिद्यायन्नचिकेतोऽत्यस्राक्षीः नैतागं स्रङ्कां वित्तमयीमवाप्तः यस्यां मज्जन्ति बहवो मनुष्याः दूरमेते विपरीते विशूची अविद्याया च विद्येति ज्ञाता विद्याभीप्सिनं नचिकेतसम्मन्ये नत्वा कामा बहवो लोलुपन्त
अविद्यायामन्तरे वर्तमानाः स्वयं धीराः पंडितं मन्यमानाः दन्द्रम्यमाणाः पर्यन्ति मूढाः अन्धेनैव नीयमाना यथान्धाः न साम्परायः प्रतिभाति बालं प्रमाद्यन्तं वित्तमोहेन मूढम् अयं लोको नास्ति पर इति माने पुनः पुनर्वशमापद्यते मे श्रवणायापि बहुभिर्यो न लभ्यः शृण्वन्तोऽपि बहवो यं न विद्युः आश्चर्यो वक्ता कुशलोऽस्य लब्ध्वा आश्चर्यो ज्ञाता कुशलानुशिष्टः न नरेणावरेण प्रोक्त एष सुविज्ञेयो बहुधा चिन्त्यमानः अनन्यप्रोक्ते गतिरत्र नास्ति अनीयान्यतर्क्यमनुप्रमाणात् नैषा तर्केण मतिरापनेया प्रोक्तानेनैव सुज्ञानाय पृष्ठ यां त्वामापः सत्यधृतिर्बतासि त्वादृगन्नो भूयान्नचिकेतः पृष्ठा जान्यामहं शेवधिरीत्य नित्यं न ह्यध्रुवै प्राप्यते हि ध्रुवं तत् ततो मया नाचिकेतश्चितोऽग्निः अनित्रैर्दैवै प्राप्तवानस्मि नित्यं कामस्याप्तिं जगतः प्रतिष्ठां कृतोरारनन्त्यम् अभयस्य पारं स्तोमं महदुर्गायं प्रतिष्ठां दृष्ट्वा धृत्या धीरो नचिकेतो अत्यस्राक्षीः तं दुर्दशं गूढमनुप्रविष्टं गुहाहितं गह्वरेष्टं पुराणम् अध्यात्मयोगाधिगमेन देवं मत्वा धीरो हर्षशोकौ जगाति एतच्छ्रुत्वा सम्परिगृह्य मर्त्यः प्रभह्य धर्म्यम् अणुपेतमाप्य समोदते मोदनीयं हि लब्ध्वा विवृतगं सद्मनचिकेतसम्मन्ये अन्यत्र धर्मात् अन्यत्र अस्मात् कृतात् अन्यत्र भूताच्च भव्याच्च यत्तत् पश्यसि तद्वद सर्वे वेदा यत्पदमामनन्ते तपांसि सर्वाणि च यद्वदन्ते यदिच्छन्तो ब्रह्मचर्यं चरन्ते तत्ते पदं संग्रहेण ब्रवीमि ओमित्येतत् चेंजेस एतद्देवाक्षरं ब्रह्म एतद्देवाक्षरं परम् एतद्देवाक्षरं ज्ञात्वा यो यदिच्छति तस्य तत् एतदालम्बनं श्रेष्ठम् एतदालम्बनं परम् एतदालम्बनं ज्ञात्वा ब्रह्मलोके महीयते मीटर चेंजेस न जायते म्रियते वा पशुश्चित् नायं कुतश्चिन्न बभूव कश्चित् अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे चेंजेस हन्ता चेन्मन्यते हन्तुं हतश्चेन्मन्यते हतम् उभौ तौ न विजानीतः नायं हन्ति न हन्यते अनोरणीयान् महतो महीयान् आत्मास्य जन्तोर्निहितो गुहायां तमः क्रतुः पश्यति वीतशोकः धातुप्रसादान्महिमानमात्मनः मीटर चेंजेस आसीनो दूरं वजति शयानो याति सर्वतः कस्तं मदामदं देवं मदन्यो ध्यातुमर्हति अशरीरं शरीरेषु अनवस्थेषु वस्थितं महान्तं विभुमात्मानं मत्वा धीरो न शोचति
नायमात्मा प्रवचनेन लभ्यः न मेधया न बहुताश्रुतेन यमेवैष वृणुते तेन लभ्यः तस्यैष आत्मा विवृणुते तनुगस्वाम् नाविरतो दुश्चरितान् नाशान्तो न समाहितः नाशान्तमानसो वापि प्रज्ञानैनैनमाप्नुयात् यस्य ब्रह्मञ्च क्षत्रञ्च उभे भवतवोदनः मृत्युर्यस्योपसेचन् क इत्था वेद यत्र सः ऋतं पिबन्तौ सुकृतस्य लोके गुहां प्रविष्टौ परमे परार्धे छायातपौ ब्रह्मविदो वदन्ते पञ्चाग्नयो ये च त्रिनाचिकेताः यस्येतुरीजानानाम् अक्षरं ब्रह्म यत्परम् अभयं तितीर्षतां पारं नाचिकेदगं शकेमहे आत्मानं रथिनं विद्धि शरीरं रथमेव तु बुद्धिं तु सारथिं विद्धि मनः प्रग्रहमेव च इन्द्रियाणि हयानावुः विषयांस्तेषु गोचरान् आत्मेन्द्रियमनोयुक्तं भोक्तेत्याहुर्मनीषिणः यस्त्वविज्ञानवान् भवति अयुक्तेन मनसा सदा तस्येन्द्रियाण्यवश्यानि दुष्टाश्वा इव सारथेः यस्तु विज्ञानवान् भवति युक्तेन मनसा सदा तस्येन्द्रियाणि वश्यानि सदश्वा इव सारथेः यस्त्वविज्ञानवान् भवति अमनस्कः सदा शुचिः न स तत्पदमाप्नोति संसारं चादिगच्छति यस्तु विज्ञानवान् भवति समनस्कः सदा शुचिः स तु तत्पदमाप्नोति यस्माद्भूयो न जायते विज्ञानसारथिर्यस्तु मनः प्रग्रहवान्नरः सोऽध्वनः पारमाप्नोति तद्विष्णोः परमं पदम् इन्द्रियेभ्यः पराह्यर्ताः अर्थेभ्यश्च परं मनः मनसस्तु परा बुद्धिः बुद्धेरात्मा महान् परः महतः परमव्यक्तम् अव्यक्तात् पुरुषः परः पुरुषान्न परं किञ्चित् सा काष्ठा सा परागतिः एष सर्वेषु भूतेषु गूढोत्मान प्रकाशते दृश्यते त्वग्रया बुद्ध्या सूक्ष्मया सूक्ष्मदर्शिभिः यच्छेद्वाङ्मनसि प्राज्ञः तत्तच्छेज्ञान आत्मनि ज्ञानमात्मनि महति नियच्छे तत्तच्छेच्छान्त आत्मनि उत्तिष्ठत जागृत प्राप्य वरान्निबोधत क्षुरस्य दारान्निशिता दुरत्यया दुर्गं पतस्तत्कवयो वदन्ति अशब्दमस्पर्शमरूपमव्यं तथा रसं नित्यमगन्धवच्चयत् अनाद्यनन्तं महतः परं ध्रुवं निचाय तन्मृत्युमुखात् प्रमुच्यते नाचिकेतमुपाख्यानं मृत्युर्प्रोक्तं सनातनम् उक्त्वा श्रुत्वा च मेधावी ब्रह्मलोके महीयते यैमं परमं गुह्यं श्रावेद् ब्रह्म संसदि प्रयतः श्राद्धकाले वा तदान्यन्त्याय कल्पते तदान्यन्त्याय कल्पते इति. So this first chapter started with the story, then Yamaraja gives the teaching of non-dual self and ends with, it says, Nachiketam Upakhyanam, he who with devotion recites
the highest secret of immortality, that is Upanishad and Bhagavad Gita, before an assembly of Brahmana, means pious person, men, or at the time of Shraddha, funeral ceremony, gains everlasting reward. This is the phala of listening and learning. With this, we will conclude the chanting of Kathopanishad. Now we will begin 8th chapter of Bhagavad Gita. Swami, I have extra copies if you want. ॐ श्री परमात्मने नमः। अष्टमोऽध्यायः। अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञः कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरः विसर्गः कर्म संज्ञितः अधिभूतं क्षरो भावः पुरुषश्चाधिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वर अन्तकाले च मामेव स्मरन्मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवैति कौन्तेय सदा तद्भावभावितः। तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धिः मामे वैश्यस्य संशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणम् अनुशासितारम् अनोरणीयां स्मरनुस्मरेद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यं यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्षे सर्वद्वाराणि संयम्य मनोहृदि निरुध्य च मोज्ञादायात्मनः प्राणम् आस्थितो योगधारणम् ओमित्येकाक्षरं ब्रह्म व्याहरन् मामनुस्मरन् यः प्रयाति तजं देहं स याति परमां गतिम् अनन्यचेताः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयमशाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः आब्रह्मभुवनान् लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिं युगसहस्रान्तां ते होरात्रविदो जनाः अव्यक्ताद्व्यक्तयः सर्वाः प्रभवत्यहरागमे
रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसंज्ञके भूतग्रामस्य एवायं भूत्वा भूत्वा प्रलीयते रात्र्यागमे वशः पार्थ प्रभवत्यहरागमे परस्तस्मात्तु भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यस्य सर्वेषु भूतेषु नश्यस्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः तमाहुः परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषस्य परपार्थ भक्त्या लभ्यस्त्वनन्यया तस्या सर्वभूतानि येन सर्वमिदं ततं यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिर्रः शुक्लः षण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिः योगी प्राप्य निवर्तते शुक्लकृष्णे गतिः ह्येते जगतः शाश्वते मते एकया यात्यनावृत्तिम् अन्यया वर्तते पुनः नैते श्रुति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत्पुण्यफलं प्रदिष्टम् अत्तेति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति सत्यम् ॐ तत्सत् यत् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो नाम अष्टमोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः हरिः ओम्. We successfully completed the chanting of Kathopanishad and Bhagavad Gita. Now we'll chant 5 Shanti mantras. Om Shanno Mittasham Varunaha Shanno Bhavatparyama Shanna Indro Brihaspatihi Shanno Vishnururkramaha Namo Brahmane Namaste Vagyo Tvameva Pratyaksham Brahmasi Tvameva Pratyaksham Brahma Vadishyami Rutam Vadishyami Satyam Vadishyami Tanmamavatu Tadvaktaramavatu Avatu Mam Avatu Vaktaram. Om Shanti Shanti Shantihi Shanno Mittasham Varunaha Shanno Bhavatvaryama Shanna Indro Brihaspatihi Shanno Vishnururkramaha Namo Brahmane Namaste Vagyo Tvameva Pratyaksham Brahmasi Tvameva Pratyaksham Brahma Vadisham Rutamabadisham Satyamabadisham Tanmamavit Tadvaktaramavit Avinmam Avid Vaktaram. Om Shanti Shanti Shantihi Om Sahana Bhavatu Sahana Bhunaktu Sahavidyam Karavavahai Tejasvinavadhitamastu ma vidvishavahai. Om Shanti Shanti Shantihi Bhaddam Karnebhi Shrunuyama Devaha
भद्रं पश्येमाक्षभिर्यजत्ताः तिरैरङ्गैस्तुष्टभागं सस्तनूभिः विषेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्ददातु ॐ शान्ति शान्ति शान्तिः ॐ यच्छन्दसां वृषभो विश्वरूपः छन्दोभ्योऽध्यमृतात् सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयासं शरीरं मे विचर्षणो जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुमौ ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय ॐ शान्ति शान्ति शान्तिः. Move forward with our program. So next would be Swami Viditatmanji's written message. I met Swami Omkaranandaji in Rishikesh, 1983. That's the time Swamiji came with a huge group for a family camp. There are about 200 people, and we have to go to Delhi and receive them. Very nice group. And that was the time I met Swami Omkaranandaji. After that, our association continued. Then when I was in Coimbatore in 1990, again Swamiji was invited there to give chanting classes for the course, which was attended by Samatha and so many other people. So he taught chanting, and I also attended Swamiji's chanting classes. Then we had a privilege of inviting him to our apartment in Coimbatore, and he would always freely come there and have Bhiksha with Swami Paramatmanji. So we have a lot of memories, and the time spent with Omkaranji are still very fresh and clear. And 2017, Swamiji came here and did Bhashya Parayana in Sringeri Matham. Bhashya Parayana requires a lot of pandityam and how to do the Bhashya Parayana. Swamiji did that, and we invited him here, and Swamiji performed Puja Swamiji's Samadhi, or second or the 17, it was, second Samadhi day. Very elaborately Omkaranji Swamiji performed, and Swami Tattvadanji chanted Ashtotra on that day. It was very special and rare occasion. So moving forward, this is the message sent by Swami Viditatmanji about Swami Omkaranandaji. Shri Swami Omkaranandaji was a Mahatma in the true sense of the word, a large-hearted sadhu with universal love and compassion. His inner joy manifested as his ever-smiling face and very friendly and unassuming interaction with whoever came in contact with him. Naturally, the few occasions when I had personal association with Sri Swamiji have left a pleasant and lasting memory. Swamiji invited me to visit Vedapuri, that is in Theni, in Tamil Nadu, and I am happy that it became possible to spend several days in the beautiful ashram in 2017 with several friends, and we enjoyed the love and hospitality and under the guidance of Shri Swamiji. Visited several important shrines. We enjoyed the darshan and the puja in the grand Dakshinamurti temple and great meals in the ashram.
Sri Swamiji, that is Omkaranji, was always ready to extend help whenever required, and we received his guidance for performing elaborate religious ceremonies, including the ceremonies during the Shatabhishekam of this Swami, Svidithatmananji. I know that his departure from this world is a loss for countless people, and it is a personal loss for me, and I will always miss that laughter and warmth. Swami Vidithatmananji. Now we'll conclude the program with 2 more items. That is, first you will do slide presentation, or so slide. We have few pictures collected from John Vaughan from California and Ganeshan Mahadevan from New Jersey. He was also closely following his teachings, and when Swamiji came here, few pictures were taken. Very nice when Swamiji was very young. You can see with Swami Paramarthanji in Rishikesh. So let us view them and enjoy those days. After that, Swami Paramarthanji's tribute to Swami Omkaranji audio message for 10 minutes, and we'll conclude the program. Thank you. वाग्यज्ञेन कल्पताम् ॐ प्रातस्मरणम् प्रातस्मरामि हृदि संस्फुरदात्मतत्त्वम् सच्चित्सुखं परमहंसगतिं तुरीयम् यत्स्वप्नजागरसुषुप्तिमवैति नित्यम् तद्ब्रह्मनिष्कलमहं न च भूतसङ्घः प्रातर्भजामि मनसा वचसामगम्यम् वाचो विभान्ति निखिला यदनुग्रहेण यन्नेति नेति वचनैर्निगमा अवोचुः तं देवदेवमजमच्युतमाहुरग्र्यम् प्रातर्नमामि तमसः परमर्कवर्णम् पूर्णं सनातनपदं पुरुषोत्तमाख्यम् यस्मिन्निदं जगदशेषमशेषमूर्तौ रज्ज्वां भुजङ्गमइव प्रतिभासितं वै रज्ज्वां भुजङ्गमइव प्रतिभासितं वै ॐ ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। As you all know, Swami Omkarananda, a great Mahatma of Sanatana Dharma, attained Mahasamadhi yesterday. On this occasion, I would like to remember his glories and his contributions to Sanatana Dharma. Swami Omkarananda was a multifaceted personality. He had a very vast knowledge of
different branches of scriptural literature, both in Sanskrit and in Tamil. Whether it is the Vedas or the Vedanta, whether it is Tarka or Vyakaranam or Agama Shastra or Yoga Shastra or Jyotisha Shastra, you name any branch of science, he had a vast knowledge. And it was not merely a theoretical knowledge. He had an equally wide experience in the practical aspects of all these different branches also, which is very, very rare. And in addition to this vast knowledge and vast experience, he had all the leadership qualities also to head any institution and put his knowledge and experience into full service. And he was full of dynamism, drive and enthusiasm to take up more and more and to contribute more and more. And he worked hard day and night in this area. But the downside of this was he had no time for sleep, nor did he have time for taking care of his health. And it is this downside that we are experiencing now. Until now, we experienced the upside, but now we are facing the downside of that. And during his time, he played multiple roles. He was the Matadhipati of Pudukottai Bhuvaneshwari Peetham, and there he is constructing a huge temple for goddess Bhuvaneshwari. It is in progress and waiting for Kumbhabhishekam. And he has founded his own institution at Theni near Madurai. And through this institution, he is serving the society in various capacities, religiously, spiritually, socially, culturally. In various capacities, he is contributing through the Theni institution. And of course, he is teaching all the time, all these sciences. And of course, he was the head of Dharma Rakshana Samiti also. The very fact that Dayananda Swamiji chose him as his successor to head the Dharma Rakshana Samiti shows Pujya Swamiji's confidence in the abilities and leadership of Swami Omkarananda. And during all these years, Omkarananda validated Dayananda Swamiji's choice. In fact, you can talk much more about him. Personally, I have been associated with him for the last 33 or 34 years. He stayed with me for a few years and studied Vedanta with me. I consider myself fortunate
to have a disciple like him. And since we had several common interests, we became very, very close and we enjoyed each other's company. In fact, we were looking for opportunities to come together and stay together as long as possible. And we had several such occasions and we thoroughly enjoyed each other's company. And naturally, I am going to sorely miss his company and his physical presence. However, I am not going to question Bhagavan's will or Bhagavan's wisdom or Bhagavan's fairness in keeping with our scriptural teaching. I wholeheartedly accept this experience that Bhagavan has given me in the form of my physical loss of him. As an individual jiva, I wholeheartedly surrender to the will of God and I accept this event with humility and a devotion. Scriptures themselves guide us with regard to how we should respond on occasions like this. When a Mahatma attains Mahasamadhi, how should we respond? Scriptures clearly state that it should not be treated as an occasion for mourning. It is not a mourning period. We have to take it as an auspicious occasion when a Jivan Mukta is attaining Videha Mukti and is merging into the Lord. Thus Swami Omkarananda has merged into the Lord and he is making himself available, one with the Lord. He is making himself available everywhere and at all times. So he will continue to be with us, inspiring us and guiding us. With this, I conclude this message and I will chant a Vedic mantra and conclude. Vedanta Vijnana Sunischitartha Sannyasa Yogad Yataya Shuddha Sattva Te Brahma Loke Tu Parantakale Paramritat Parimuchyanti Sarve. Om Shanti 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 Harihi Om.